स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम् अताम्र कोमलजटाकटितेन्दुरेखम् आलोकये वटतटी निलयं दयालुम्। विश्वं दर्पण दृश्यमाना नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम्। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजस्यान्तरीवाङ्करो जगदनीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्र्यचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणाब्धवेन्न पुनरावृत्तिर्भवाम्भोनिधौ। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। नानाचित्र घटोदर स्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादि करणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत्। तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमास्वाहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पित महाव्यामोह संहारिणे। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। राहुग्रस्त दिवाकरेन्दुसदृशो माया समाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषोत्तः पुमान् प्रागस्वाप्समिति प्रबोध समये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बाल्यादिष्वपि
स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्र्या भद्र्या तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये भूरं भास्य नलो नीलोऽम्बर महरनाथो हिमांशुः पुमान इत्याभाति चराचरात्मकम् इदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परास्मात् विभो तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। मन्दस्मितं स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम् अताम्र कोमल जटाकटितेन्दुरेखम् आलोकय वटतटी निलयं दयालुम् विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये बीजस्यान्तरीवाङ्करो जगदीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्र्यचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणाब्धवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये नानाचित्
इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः। स्त्रीबालान्धजडोपमात्स्वाहमिति भ्रान्ता भृशं वादिनः। मायाशक्तिविलासकल्पित महाव्यामोह संहारिणे। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। राहुग्रस्त दिवाकरेन्दु सदृशो माया समाच्छादनात्। सन्मात्रः करणोपसंहरणतो यो भूत्सुषोत्तः पुमान्। प्रागस्वाप्समिति प्रबोध समये यः प्रत्यभिज्ञायते। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति। भजतां यो मुद्र्या भद्र्या। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः। शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः। स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। भूरं भास्य नलो नीलोऽम्बर महर्नाथो हिमांशुः पुमान्। इत्याभाति चराचरात्मकम्। इदं यस्यैव मूर्त्यष्टकम्। नान्यत् किञ्चन विद्यते विमृशताम्। यस्मात् परास्मात् विभो। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। मन्दस्मितं स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम्। अताम्र कोमल जटाकटितेन्दुरेखम् आलोकय वटतटी निलयं दयालुम्। विश्वं दर्पण दृश्यमाना नगरी तुल्यं निजान्तर्गतं। पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया। यः साक्षात् कुरुते प्रबोध समये स्वात्मा
इदं श्री दक्षिणामूर्तये बीजस्यान्तरीवाङ्करो जगदीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्र्यचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणाद्धवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये नानाचित्र घटोदर स्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादि करणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमास्वाहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पित महाव्यामोह संहारिणे तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये राहुग्रस्त दिवाकरेन्दुसदृशो माया समाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषोत्तः पुमान् प्रागस्वाप्समिति प्रबोध समये यः प्रत्यभिज्ञायते तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनु वर्तमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्र्या भद्र्या तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः तस्मै
श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। भूरं भास्य नलो नीलोऽम्बर महरनाथो हिमांशुः पुमान इत्याभाति चराचरात्मकम्। इदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम्। यस्मात् परास्मात् विभो तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। मन्दस्मितं स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम् अताम्र कोमलजटाकटितेन्दुरेखम् आलोकये वटतटी निलयं दयालुम्। विश्वं दर्पण दृश्यमाना नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया। यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम्। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजस्यान्तरीवाङ्करो जगदनीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्र्यचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्। यः साक्षात्करणाद्धवेन्न पुनरावृत्तिर्भवाम्भोनिधौ। तस्मै श्रीगुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। नानाचित्
श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनु वर्तमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्र्या भद्र्या। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। गुरुं भास्य नलो नीलोऽम्बर महरनाथो हिमांशुः पुमान इत्याभाति चराचरात्मकम्। इदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम्। यस्मात् परास्मात् विभो तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। मन्दस्मितं स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम् अताम्र कोमल जटाकटितेन्दुरेखम् आलोकय वटतटी निलयं दयालुम्। विश्वं दर्पण दृश्यमाना नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया। यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम्। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजस्यान्तरीवाङ्करो जगददीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्र्यचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान्
छिद्र घटोदर स्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादि करणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमात्स्वाहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पित महाव्यामोह संहारिणे तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये राहुग्रस्त दिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषोत्तः पुमान् प्रागस्वाप्समिति प्रबोध समये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्र्या भद्र्या तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये भूरं भास्य नलो नीलोऽम्बर महरनाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकम् इदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परास्मात् विभो तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये मन्दस्मितं स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम् अताम्र कोमल जटाकटितेन्दुरेखम् आलोकय वटतटी निलयं दयालुम् विश्वं दर्पण दृश्यमान
तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजस्यान्तरीवाङ्करो जगददीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्र्यचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणाद्धवेन्न पुनरावृत्तिर्भवाम्भोनिधौ। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। नानाचित्र घटोदर स्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादि करणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत्। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमास्वाहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पित महाव्यामोह संहारिणे। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। राहुग्रस्त दिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषोत्तः पुमान् प्रागस्वाप्समिति प्रबोध समये यः प्रत्यभिज्ञायते तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनु वर्तमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्र्या भद्र्या। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जागृति वाय एष पुरुष
पुरुषो माया परिभ्रामितः तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। भूरं भास्य नलो नीलोऽम्बर महरनाथो हिमांशुः पुमान इत्याभाति चराचरात्मकम् इदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परास्मात् विभो तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। मन्दस्मितं स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम् अताम्र कोमल जटाकटितेन्दुरेखम् आलोकय वटतटी निलयं दयालुम्। विश्वं दर्पण दृश्यमाना नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजस्यान्तरीवाङ्करो जगदनीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्र्यचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणाब्धवेन्न पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। नानाचित्र घटोदर स्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादि करणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत् तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। देहं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमात्स्वाहमिति भ्रान्ता भृशं वादिनः
श्री दक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनु वर्तमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्र्या भद्र्या। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। भूरं भास्य नलो नीलोऽम्बर महरनाथो हिमांशुः पुमान इत्याभाति चराचरात्मकम् इदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परास्मात् विभो। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। मन्दस्मितं स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम् अताम्र कोमल जटाकटितेन्दुरेखम् आलोकय वटतटी निलयं दयालुम्। विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम्। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजस्यान्तरीवाङ्करो जगददीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्र्यचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया। तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणाब्धवेन्न पुनरावृत्तिर्भवाम्भोनिधौ। तस्मै श्री गुरुमूर्तये नमः। इदं श्री
दक्षिणामूर्तये नानाचित्र घटोदर स्थितमहादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादि करणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमास्वाहमिति भ्रान्ता भृशं वादिनः मायाशक्तिविलासकल्पित महाव्यामोह संहारिणे तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये राहुग्रस्त दिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुषोत्तः पुमान् प्रागस्वाप्समिति प्रबोध समये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्र्या भद्र्या तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जागृति वाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये भूरं भास्य नलो नीलोऽम्बर महरनाथो हिमांशुः पुमान् इत्याभाति चराचरात्मकम् इदं यस्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विमृशताम् यस्मात् परास्मात् विभो तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये मन्दस्मितं स्फुरितमुग्धमुखारविन्दं कन्दर्पकोटिशतसुन्दरदिव्यमूर्तिम् अताम्र कोमल जटाकटितेन्दुरेखम् आलोकय वटतटी निलयं दयालुम्
विश्वं दर्पण दृश्यमाना नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये बीजस्यान्तरीवाङ्करो जगदनीदं प्राणिर्विकल्पं पुनः माया कल्पितदेशकाल कलना वैचित्रचित्रकृतं मायावीव विजृम्भयत्यपि महायोगीव यः स्वेच्छया तस्मै श्री